अथ श्री विश्वनाथष्टक जटाकलापम् गौरीरन्तर विभूषितम भाग नारायण प्रियमनपहार ीपुरपतिं भज विश्वनाथम् वाचामगोचरमनेकगुणास्वरूपं वा गीशविष्णुसुरसेवितपादपीठं वामेन विग्रहवरेण कलात्रवन्तम् वाराणसीपुरपतिं भज विश्वनाथम् भूताधिपं भुजगभूषणभूषिताङ्गं व्याघ्राजिनाम्बरधरं जटिलं त्रिनेत्रं पाशाङ्कुशाभयवरप्रदशूलपाणिम् वाराणसीपुरपतिं भज विश्वनाथं सीतां सुशोभितकिरीटविराजमानं भाले क्षणानलविशोषितपञ्चबाणं वाराणसी पुरपतिं भज विश्वनाथं पञ्चाननं दुरितमात्तमतङ्गजानां नागान्तकं दनुजपुङ्गबपन्नगानां दावानलं मरणशोकजराटवीनाम् वाराणसी पुरपतिं भज विश्वनाथं तेजोमयं सगुणनिर्गुणमाद्वितीयमानन्दकन्दमपराजितमप्रमेयं नागात्मकं सकलनिष्कलमात्मरूपम् वाराणसीपुरपतिं भज विश्वनाथं रागादिदोषरहितं स्वजनानुरागं वैराग्यशान्तिनिलयं गिरिजाशहायं। माधुर्यधैर्यशुभगं गरलाभिरामम् वाराणसीपुरपतिं भज विश्वनाथम् आसां विहाय परिहृत्य परस्य निन्दां पापे रतिं च सुनिवार्य मनः समाधौ आदाय हृत्कमलमध्यगतं परेशं वाराणसी पुरपतिं भज विश्वनाथं स्तवनं शिवस्य व्याख्यातमष्टकमिदं पठते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् विश्वनाथाष्टकमिदं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सः मोदते शिवेन सः मोदते